व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिगरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतवृषदैरंशुप्लावयन् माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः। समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। ह्यस्तने तावत् दादा घ्वदा इति सूत्रस्य व्याख्यानं सम्पन्नम् अभवत्। अद्य आद्यन्तवदेकस्मिन् इति सूत्रस्य व्याख्यानं विधातुं वयम् उपस्थिताः स्मः। एतत् सूत्रम् अतिदेशसूत्रं वर्तते। अतिदेशसूत्रत्वं नाम बाधज्ञानसमकालिकत्वे सति तद्धर्माभावत्वावच्छिन्नविशेष्यता निरूपित तद्धर्माच्छिन्न प्रकारताशाली ज्ञानत्वे सति सूत्रत्वम् अतिदेशसूत्रत्वं भवति। तात्पर्यं किमस्ति यत् वयं जानीमः यत् अयम् एतद्धर्मावच्छिन्नः नास्ति, तथापि तद्धर्मावच्छिन्नत्वेन तस्य ज्ञानं क्रियते। यथा तत्र एतदेव ज्ञानं तत्र आहार्यज्ञानमपि कथ्यते। वादज्ञानसमकालिके इच्छाजन्यं ज्ञानम् आहार्यज्ञानं। यदा तत्र रामाय इत्यत्र रामङ्गे इत्यवस्थायां यदा अङ्गेर्य इति सूत्रेण अङ्गे इत्यस्थाने य इति आदेशः भवति, तत्र यद्यपि सुत्वं य इत्यत्र नास्ति, तत्सूत्रत्वं च प्रत्ययत्वं च अस्थानयुदादेशो नलविधौ इति सूत्रेण तत्र आरोप्यते। यतोहि तत्र प्रत्ययत्वम् एतदेव नास्ति, यतोहि तत्र प्रत्ययेन तस्य विधानं नास्ति, आदेशत्वेन विधानं वर्तते। तो प्रत्ययत्वधर्माभावात् अत्र सुपि च इति सूत्रस्य प्रवृत्तेरभावात् रामा इति रूपस्य सिद्धिः न भवितुमर्हति इति कृत्वा स्थानयुदादेशो नलविधौ इति सूत्रेण यकारे प्रत्ययत्वधर्मः आरोप्यते। अतः यद्यपि यकारः प्रत्ययत्वधर्मावच्छिन्नः नास्ति, तथापि अनेन सूत्रेण स्थानिवदादेशो नलविधौ इत्यनेन प्रत्ययत्वधर्मस्य आरोपात् सः यकारः प्रत्ययत्वेन व्यवह्रियते। तेन सुविच इति सूत्रेण तत्र दीर्घः भवति। एवमेव सर्वत्र ज्ञायते। तत्र एते अतिदेशाः तत्र सप्तविधाः सन्ति। निमित्तातिदेशः, व्यपदेशातिदेशः, तादात्म्यातिदेशः, शास्त्रातिदेशः, कार्यातिदेशः, रूपातिदेशः, अर्थातिदेशः। यथा तत्र निमित्तातिदेशः वर्तते पूर्ववत्सनः। तो पूर्ववत्सनः इत्यत्र सन्वद्भावः भवति। तो अत्र निमित्त अर्थात् सन् परे यत् कार्यं भवति, तो तत्र सन्वद्भावात् सन् प्रत्ययं निमित्तीकृत्य यानि कार्याणि तानि कार्याणि तत्रापि भवन्ति। अतएव अत्र निमित्तातिदेशः क्रियते। एवं व्यपदेशातिदेशः। व्यपदेश इत्यस्य विशिष्टः अपदेशः व्यवहारः इति व्यपदेशः। तत्र व्यपदेशस्य विशिष्टव्यवहारस्य अतिदेशः। एतस्य उदाहरणं भवति यथा एतदेव सूत्रम् आद्यन्तवदेकस्मिन् इति। तत्र यद्यपि सः एकाकी वर्तते, असहायः वर्तते, तत्र आद्यत्वमपि नास्ति, अन्त्यत्वमपि नास्ति। यतोहि
तत्र आदिर्नाम किम सत्यन्यस्मिन् यस्मात् पूर्वं नास्ति सः आदि। एवमेव सन्यत सत्यन्यस्मिन् यस्मात् परम नास्ति पूर्वमस्ति सः अन्तः। तो एवं अन्त्यत्व व्यवहारः तत्रैव भवति यत्र तस्मात् पूर्वं किञ्चित् स्यात् परं न स्यात्। एवं आदि व्यवहारः अपि तत्रैव भवति यस्मात् परमस्ति किन्तु पूर्वं नास्ति किमपि। अतएव यः असहायः एकाकी भवति तत्र आद्यत्व व्यवहारः अन्त्यत्व व्यवहारः न भवितुमर्हति इति कृत्वा अत्र अव्यपदेशः, अत्र केवलम् एकाकिनी तत्र आद्यत्व व्यपदेशः अन्त्यत्व व्यपदेशः भवति। अतएव तत्र व्यपदेशस्य व्यवहारस्य विशिष्ट व्यवहारस्य तत्र अतिदेशः क्रियते। अस्मात् हेतुः व्यपदेशातिदेशः एतस्य उदाहरणं भवति आद्यन्तवदेकस्मिन् इति। एवमेव तादात्म्यातिदेशः एतस्य उदाहरणं भवति सुबामन्त्रिते पराङ्गवत् स्वरे, पराङ्गवत् भावः भवति अत्र। तो अत्र तादात्म्यातिदेशः तत् परङ्गत्वं तत्र स्थाप्यते। एवं तत्र शास्त्रातिदेशः इत्यस्य उदाहरणं कालेभ्यो भववत् इति सूत्रम्। अत्र शास्त्रातिदेशस्य एतत् उदाहरणं वर्तते। एवमेव तत्र कार्यातिदेशः यस्थानिदादेशो नल्विधौ इति सूत्रं भवति कार्यातिदेशस्य उदाहरणत्वेन। अत्र स्थानिनि यः धर्मः तस्य धर्मस्य अतिदेशः भवति आदेशे, तेन आदेशे तत्र यत् कार्यं स्थाने भवति तत् कार्यम् आदेशे भवति। अतः कार्यातिदेशस्य एतत् उदाहरणम्। एवं रूपातिदेशस्य उदाहरणं वर्तते। एवं तत्र शास्त्रातिदेशः कार्यातिदेशः इत्यस्य उदाहरणं शास्त्रातिदेशस्य उदाहरणं भवति स्थानिदादेशोर्विधौ। एवमेव कार्यातिदेशस्य उदाहरणं भवति लुप् युक्तिवद् व्यक्तिवचने। अत्र लुप् युक्तिवद् व्यक्तिवचने एतत् तत्र रूपातिदेशस्य उदाहरणं भवति। एवं अर्थातिदेशस्य स्त्रीपुंवच्चि इति उदाहरणं वर्तते। तो एवं व्यवहारः एतस्य विषये वर्तते। कैयटः आद्यन्तवदेकस्मिन् इत्यत्रापि तत्र कार्यातिदेशत्वं स्वीकरोति तथा प्रतिपादयति। अत्र आद्यन्तवदेकस्मिन् इति सूत्रे पूर्वम् एतस्य सूत्रस्य अर्थः भवति एकस्मिन् अर्थात् असहाये क्रियमाणं कार्यम् आदौ इव अन्त इव स्यात्। अत्र आद्यन्तवत् तत्र तो अत्र आदिश्च अन्तश्च इति आद्यन्तौ आद्यन्ताभ्यां तुल्यम् इति आद्यन्तवत् तेन तुल्यं क्रिया चेत् वतिः इति सूत्रेण अत्र वति प्रत्ययः आद्यन्तवत् इति एतस्य स्वरूपं भवति। एकस्मिन् इत्यत्र एक शब्दः संख्यावाची नास्ति अपितु असहायवाची वर्तते। अतएव एतस्य एकस्मिन् इत्यस्य असहाये इत्यर्थः वृत्तौ कृतः वर्तते। बहुष्वपि व्यवस्थितस्य एकत्व संख्या अस्ति। अत्र एकस्मिन् इत्यनेन कथं भवति, अत्र एकस्मिन् इति उपमेये सप्तमी निर्देशात् आद्यन्तवत् इत्युपमानात् सप्तम्यन्तात् अत्र वतिः विज्ञायते। अत्र वति प्रत्ययः वर्तते। यथा अत्र मथुरावत् पाटलिपुत्रे प्राकारः एवं रूपेण अत्र व्यवहारः वर्तते। अत्र वस्तुतः द्वयोः उपमानेपमेययोः आधाराधेय संबंध प्रतिपादनं तत्र मथुरावत् पाटलिपुत्रे इत्यत्र वाक्ये भवति। तो तत्र समान विभक्तिकत्वम् आवश्यकं भवति। यत्र भिन्न विभक्तिकत्वं तत्र उपमेय उपमानोपमेय भावस्य प्रतीतिः न स्यात् इति कृत्वा सर्वत्र तत्र
समान विभक्तिकत्वे एव स्थितिर्भवति। मथुरावत् पाटलिपुत्रे प्राकारः एवं रूपेण तत्र अत्र ये सप्त अतिदेशाः पूर्वं कथिताः, निमित्तातिदेशः, व्यपदेशातिदेशः, तादात्म्यदेशः, शास्त्रातिदेशः, कार्यातिदेशः, रूपातिदेशः, अर्थातिदेशः, एतेषु सर्वेषु अतिदेशेषु प्राधान्यं भवति कार्यातिदेशस्य। अतएव कैयटः कथयति सर्वातिदेशानां कार्यातिदेशस्य प्राधान्यात् तस्यैव इह आश्रयणम्। किन्तु अन्ये ग्रन्थकाराः तत्र पदमञ्जरीकाराः प्रभृतयः आद्यन्तपदेकस्मिन् इत्यत्र व्यपदेशातिदेशं स्वीकुर्वन्ति, किन्तु कैयटः अत्र कार्यातिदेशं स्वीकरोति। अत्र किं करणीयम्? कार्यातिदेशस्य एतत् उदाहरणं स्यात् वा अथवा तत्र व्यपदेशातिदेशस्य वा उदाहरणम् एतत् स्यात्? वस्तुतः किमस्ति, सर्वे अतिदेशाः ये सन्ति तत्र मुख्यं किं वर्तते? कार्यविधानमेव सर्वत्र भवति। तो कार्यविधानस्य प्राधान्यात् सर्वेषु तत्र कार्यातिदेशत्वम् अनुस्यूतं वर्तते, किन्तु स्वरूपदृष्ट्या तेषां भेदः कथितः वर्तते इति कृत्वा एतेषां तादृशं स्वरूपत्र प्रतिपादितम्। अतएव तत्र नागेशभट्टः कथयति रूपनिमित्त तादात्म्य शास्त्र व्यपदेश कार्यादेशानां मध्ये इत्यर्थः प्राधान्यात् सर्वेषां कार्यार्थत्वात् इति भावः। अर्थात सर्वेषां यत् स्वरूपं वर्तते देशानां तत्र कार्यार्थत्वम् एव वर्तते इति कृत्वा कार्यातिदेशत्वम् अत्र स्वीक्रियते। वस्तुतः अत्र व्यपदेशातिदेशत्वम् एव वर्तते इति स्वीकरणीयम्। एवम् अत्र विचारः भवति। भाष्यकारः एतस्य प्रयोजनविषये चिन्तयति किमर्थम् इदम् उच्यते, अर्थात एतस्य सूत्रस्य आवश्यकता अस्ति न वा इति विचारः भवति। वार्तिककारः अत्र कथयति सत्यन्यस्मिन् आद्यन्तवद् भावादेकस्मिन् आद्यन्तवद् वचनम्। किं तात्पर्यम् एतस्य वार्तिकस्य? भाष्यकारः व्याख्याति। सः कथयति एतस्य सूत्रस्य अर्थनिर्धारणात् पूर्वं सूत्रघटकानि यानि पदानि तेषाम् अर्थज्ञानम् अपेक्षते। तत्र पूर्वम् आदिपदार्थः, अन्तपदार्थः, तुल्यपदार्थः, एकस्मिन् पदार्थः, एतेषां समेषां ज्ञानम् अपेक्षितं भवति। भाष्यकारः प्रतिपादयति पूर्वम् आदिपदार्थं सत्यन्यस्मिन् यस्मात् पूर्वं नास्ति परमस्ति स आदिः इत्युच्यते। तो सति अन्यस्मिन् अर्थात यस्मात् तत्र परम पूर्वं किमपि नास्ति किन्तु परम वर्तते किमपि। तो सति अन्यस्मिन् यस्मात् पूर्वं नास्ति परम अस्ति सः आदि भवति। एवं सति अन्यस्मिन् यस्मात् परम नास्ति पूर्वम् अस्ति सः अन्तः इत्युच्यते। तो सति अन्यस्मिन् आद्यन्तवद् भावात् एतस्मात् कारणात् एकस्मिन् आद्यन्तापदिष्टानि कार्याणि न सिद्ध्यन्ति इष्यते च स्युः तानि अंतरेण यत्नं न सिद्ध्यन्ति इति एकस्मिन् आद्यन्तवद् वचनम् एवं अर्थम् इदम् उच्यते। अर्थात यानि कार्याणि तत्र आदिम उद्दिश्य भवन्ति ते आदौ भवतः, यानि कार्याणि तत्र अंतम उद्दिश्य भवन्ति ते अंत विषये भविष्यन्ति। किन्तु कश्चन एवं भूतः यत्र आदि व्यवहारः अपि न भवितुमर्हति अंत व्यवहारोऽपि न भवितुमर्हति तत्र कार्यं कथं स्यात्? तो एवं यः एवं भूतः वर्तते सत्यन्यस्मिन् तत्र आद्यन्तवद् भावात् एतस्मात् कारणात् एकस्मिन् आद्यन्तापदिष्टानि कार्याणि न भविष्यन्ति। तत्र किन्तु कार्यस्य आवश्यकता वर्तते, इष्यते च स्युः।
तो तानि कथं स्युः यावत् किमपि तत्र वचनं न स्यात् तत्र तत्र तानि कार्याणि न भवितुमर्हन्ति। तानि अन्तरेण यत्नं नाम तत्र वचनविशेषः यत्नः, तत्र यत्नपदेन वचनविशेषः, आचार्याणां वचनविशेषः यदा भवति तेन वचनेन तानि कार्याणि सिद्ध्यन्ति। अत्र किमपि तादृशं किमपि वचनं नास्ति येन केवलम् असहाये केवलम् एकः एव यः प्रत्ययः या कश्चन अन्यः वर्तते तम उद्देश्य तत्र आदिदेशकं कार्यं स्यात् अथवा अन्तोद्देशकं कार्यं स्यात्। तो अंतरेण यत्न सिद्ध्यन्ति इति एकस्मिन् आद्यन्तवद् वचनम्, एकस्मिन्नाम असहाय यथा पूर्वस्माभिः उक्तम्। यद्यपि एक शब्दः संख्यावाची भी वर्तते, एक शब्दः प्रधानवाची अपि वर्तते, एक शब्दः तत्र एवं रूपेण तत्र असहायः एकाकी एवं एकाकी वर्तते, असहायः वर्तते, तस्य कश्चन द्वितीयः सहायकः नास्ति इति कृत्वा असहायः इत्यस्य तात्पर्यम् अत्र आगच्छति। तो एवम् अर्थम् इदम् उच्यते, अर्थात् तत्रापि केवलम् एकस्मिन् असहायः एकः एव वर्तते, तम आदिदेशकमपि कार्यं स्यात् अन्तोद्देशकमपि कार्यं स्यात्, एतदर्थम् एतद् वचनम् आवश्यकं वर्तते इति तात्पर्यम्। एव अर्थमिदम् उच्यते इत्यस्य आगच्छति तात्पर्यम्। अत्र आद्यन्तभावात् इत्यस्य तात्पर्यं भवति तस्य भावात् प्रवर्तनात् इत्यर्थः। आद्यन्तभाव इत्यस्य प्रश्नः भवति अस्ति प्रयोजनमेतत्, अर्थात् एतत् सूत्रस्य प्रयोजनम् अस्ति। एतत् प्रश्नं कथं जातम् अस्ति प्रयोजनमेतत्? तात्पर्यम् इदमस्ति, यदा किमपि उपायान्तरं स्यात् एतत् वचनं विनापि कार्यसिद्धये तर्हि एतद् वचनं न करणीयं भवेत्। अतएव अयं प्रश्नः भवति अस्ति प्रयोजनम् एतत् इति। भाष्यकारः कथयति किं तर्हि इति, अर्थात् प्रयोजनम् अस्ति, अतएव एतत् तत्र सूत्रं कृतं वर्तते। भाष्यकारः वार्तिककारः अत्र पुनः कथयति तत्र व्यपिदेशवद् वचनम्, अर्थात् तत्र व्यपिदेशवद् भावः वक्तव्यः, व्यपिदेशवदेकस्मिन् कार्यं भवति इति वक्तव्यम्। व्यपिदेशवदेकस्मिन् इति तत्र परिभाषापि वर्तते, अर्थात् आद्यन्तवदेकस्मिन् इति सूत्रं न भवतु, व्यपिदेशवदेकस्मिन् इति सूत्रं भवतु। विशिष्टः अपदेशः व्यपदेशः, व्यपदेशः विशिष्ट व्यवहारः अस्ति, अस्य असौ व्यपदेशी, व्यपदेशना तुल्यम् इति व्यपदेशवत्। एवं व्यपदेशवद् वचनम् एतस्य तात्पर्यं वर्तते। तो एकस्मिन् असहाये व्यपदेशवद् भावः भवति इति सूत्रस्य तात्पर्यम् आगच्छति। प्रश्नः भवति यत् किं प्रयोजनम्, अर्थात् एतस्य वाक्यस्य करणस्य प्रयोजनं किमस्ति? अत्र कैयटः पूर्वम् एतस्य विदेशिवद् वचनम् इत्यस्य विषये कथयति, सिद्ध्यर्थं व्यापकं कर्तव्यम् इत्यर्थः। अर्थात् आद्यन्तवदेकस्मिन् इति केवलं स्यात् तर्हि तत्र आदिम् उद्दिश्य यत् कार्यम् अन्तम् उद्दिश्य यत् कार्यं तद्विषये एव एतस्य प्रवृत्तिः स्यात् इति सूत्रस्य। केवलम् एकस्मिन् तत्र असहाय विषये, किन्तु विदेशवद् वचनं यदा भवति तर्हि आदि भिन्नं यद् वर्तते अन्त भिन्नं यद् वर्तते उद्देश्यं तत्रापि कार्यं स्यात्, एतदर्थं विदेशवद् वचनम् इति वार्तिकं वा करणीयं भवति, एतस्य तात्पर्यम्। अनयैव रीत्या अत्र व्यपदेशवदेकस्मिन् इति परिभाषायाः स्वरूपं तत्र वार्तिककार्यरीत्या भाष्यकार्यरीत्या सिद्ध्यति। अत्र
प्रश्नः भवति किं प्रयोजनम्, अर्थात एतस्य वचनस्य किं प्रयोजनं वर्तते व्यवदेशवदे कस्मिन् इत्यस्य। भाष्यकारः प्रतिपादयति, पूर्वं वार्तिककारः एव कथयति, एकाचो द्वे प्रथमार्थम्, अर्थात प्रथमस्य एकाचः द्वे भवतः। तो प्रथमस्य एकाचः द्वे भवतः इति यत् वर्तते एकाचे द्वे प्रथमस्य इत्यत्र, अत्र एकाच इत्यत्र बहुव्रीहि निर्देशः वर्तते। एकः अच अस्मिन् एवं भूतः यः समुदायः सः एकाच वर्तते। एवं यदा क्रियते तदा यत्र एकः अच वर्तते अन्येपि अच भिन्नाः हल वर्णाः सन्ति, यथा पच इति वर्तते। तत्र पच धातोः लिट् लकारे लिट् धातुरभ्यासस्य इति सूत्रेण यदा द्वित्वस्य प्राप्तिर्भवति तदा पच इत्यत्र द्वित्वं स्यात्, यतोहि पच इति समुदायः अस्ति। अत्र एकः अच अस्ति अस्मिन्, असौ या अस्य एवं भूतः धातु भवति पच इति, तस्य द्वित्वं स्यात्। तेन पपाच एवं पठ धातु वर्तते पपाठ पपाच इति रूपं सिद्ध्यति। किन्तु यत्र केवलम् एकः एव अच भवति, अजमात्रं वर्तते, यथा इण्गतौ धातुः ऋगतौ इति धातुः। तो इण्गतौ इति धातोः तत्र इकारमात्रं केवलं वर्तते। तो अत्र अन्यः कश्चन वर्तत एव न च हलवर्णः न च कश्चन अच वर्णः। अच वर्णः स्यात् चेत् तर्हि द्व्यच् स्यात्, एकाच तो व्यवहारः न स्यात्। अत्र हल स्यात् तदा एकाच तो व्यवहारः भवितुमर्हति, किन्तु यथा पठ इत्यत्र पच इत्यत्र, किन्तु अत्र तु केवलं इ मात्रं रि मात्रं वर्तते। तो अत्र द्वित्वमेव न स्यात्। यदा व्यविदेशवदे कस्मिन् इति परिभाषा स्वीक्रियते तदा अत्र रि इति इ इति असहायः वर्तते। तो अत्रापि विशिष्ट व्यवहारवत्वम् आरोप्यते, अर्थात एकाचत्वम् आरोप्यते। तत्र एकाच आरोपित एकाचत्वस्य तत्र सत्वात्, मुख्य व्यवहारस्य सत्वात् अत्रापि द्वित्वं भवति। तेन इयाय आर इति रूपं सिद्ध्यति। एतदर्थं विदेशवदे कस्मिन् इति परिभाषायाः एतत् उदाहरणम् अत्र भवति। अतः भाष्यकारः कथयति व्यविदेशवदे कस्मिन् कार्यं भवति इत्यत्रापि सिद्धं भवति। द्वितीयं तत्र प्रयोजनं वार्तिककारः कथयति, षत्वे चादेश संप्रत्ययार्थम्, अर्थात षत्व विधानमपि आदेश संप्रत्ययार्थम एतत् आवश्यकं वर्तते। वक्ष्यति आदेश प्रत्यययोः इति अवयव षष्ठेश। आदेश प्रत्यययोः इति सूत्रम् इणकुभ्यां परस्य आदेशस्य प्रत्ययस्य यः शः तस्य मूर्धन्यादेशं विदधाति। तत्र आदेशावयवस्य प्रत्ययावयवस्य इत्यर्थः कथम् आगच्छति? तत्र उच्यते आदेश प्रत्यययोः इति सूत्रे या षष्ठी वर्तते सा अवयव षष्ठी वर्तते, स्थान षष्ठी नास्ति। तो आदेशावयवस्य प्रत्ययावयवस्य यः दंत सकारः तस्य मूर्धन्य शकारः भवति। एवं अत्र एतस्य अर्थः जायते। तेन किं स्यात्? यत्र एवं भूतः प्रत्ययः यः एकाच समुदाय रूपः वर्तते, यथा करिष्यति इत्यत्र हरिष्यति इत्यत्र तत्र स्या प्रत्ययः सेतासि लिरिटो इति सूत्रेण विहितः। तत्र षकारः यकारः अकारः इति वर्णत्रयं वर्तते। तेन प्रत्ययः स्य इति रूपः तस्य आदिभूतः यः सकारः तस्य षत्वं भवति। यतोहि प्रत्ययावयवः स सकारः जायते दंत सकारः। तेन करिष्यति हरिष्यति इत्यत्र तु भवितुमर्हति। किन्तु यत्र केवलम् एकवर्णात्मकः प्रत्ययः वर्तते, आदेशः वर्तते, तत्र कथम् एतस्य सूत्रस्य प्रवृत्तिः स्यात्? तत्र अवयवत्वाभावात्। यथा प्रयोगः वर्तते, इंद्रो मा वक्षत सदेवान् अक्षत। अत्र
वच परिभाषणे धातुः वर्तते, एवमेव तत्र अच धातुः वर्तते। अत्र किं स्यात्, अत्र वच धातोः लेट् लकारे तिप् प्रत्यये वचति इत्यवस्थायाम् इतस्य लोप परस्मैपदी सूत्रेण ति घटकस्य इकारस्य लोपे वचता इति भवति। लेटो डाटो इति सूत्रेण अत्र अडागमः जायते। सिप् बहुलं लेट् इति सूत्रेण अत्र शपं प्रबाध्य अत्र सिप् प्रत्ययः भवति। तेन अत्र वच स तो इत्यवस्थायां चकारस्य कुत्वे वक सा तो स अ तो इत्यवस्थायां सकारस्य तत्र आदेश प्रत्ययोः इत्यनेन षत्वं न स्यात्। कथं, सकारः प्रत्ययरूपः वर्तते न तु प्रत्यावयो रूपः। अतः अत्र वक्षत इति रूपस्य सिद्धिर्न स्यात्, एवमेव अक्षत इति रूपस्य सिद्धिर्न स्यात्। यदा इयं परिभाषा स्वीक्रियते तदा अत्र केवलं सकारेपि व्यभिदेशवद्भावस्य आरोपात् अत्र प्रत्ययादित्वं सत्र प्रत्यावयवत्वम् अत्र सिद्ध्यति। तेन सकारस्य षत्वे कः संयोगे क्ष इति कृते वक्षत इति रूपं जायते, एवं अक्षत इति रूपं जायते। अत्र षत्व विधानार्थं व्यभिदेशवदे कस्मिन् इति परिभाषायाः तत्र स्वीकृतिः आवश्यकी जायते। अतः व्यभिदेशवद्भाववदे कस्मिन् इति परिभाषा स्वीक्रियते। अत्र प्रश्नः भवति, सतर्हि व्यपिदेशवद्भावो वक्तव्यः, अर्थात् आद्यन्तवदे कस्मिन् इति सूत्रं यद् वर्तते तस्मिन् सूत्रे वर्तमानेपि किं व्यपिदेशवदे कस्मिन् इति विभाषायाः स्वीकारः आवश्यकः अस्ति न वा? अत्रोच्यते न वक्तव्यः, अर्थात एतस्याः परिभाषा आवश्यकता नास्ति। तो अवचनात् लोक विज्ञानात् सिद्धं समाधानं वदति कार्तिककारः, अवचनात् लोक विज्ञानात् सिद्धं, अर्थात अवचनात् नाम अंतरेणैव वचनं लोक विज्ञानात् सिद्धमेतत्, अर्थात वचनं विनापि लोक व्यवहारादेव एतस्य सिद्धिर्जायते। लोक व्यवहारे कथं भवति एतादृशः व्यवहारः? तो अत्र लोक व्यवहारे किमपि वचनं न भवति, तथापि सर्वाः अपि क्रियाः प्रवर्तन्ते वचनं विनापि। अतएव अत्र अवचनात् लोक विज्ञानात् इति सिद्धम्। अवचनं नाम वचनरहितं यल्लोक विज्ञानं, तस्मात् लोक विज्ञान अर्थात लोक व्यवहारादेव इति सिद्ध्यति। अत्र इया इति इण् धातुः प्रयोग भेदा तत्र बहुरूपः एतस्य, यत एति भवति, इतः भवति, यन्ति, अयनम्, आयकः, अगात्, गमयति, एवं अनेकानि रूपाणि एतस्य भवन्ति। तो तस्य अयम् एकः अवयवः अच् एवं रूपेण तस्य लक्षणं कथञ्चित् क्रियते, तेन तादृशः व्यवहारः अत्र भवितुम् अर्हति। अपि च अर्थवतोः धातोः अयं वर्णरूपः एकाच्, यदा एवं भूतः अर्थः क्रियते तो अर्थस्य त्यागोपादानाभ्याम् अत्र केवलम् इकारेपि एकाच् व्यवहारः भवति। यथा शिलापुत्रकस्य शरीरम् इति व्यवहारः जायते। शिलापुत्रकस्य शरीरम् इत्यत्र यत् शिलापुत्रकं तदेव शरीरमपि वर्तते, तद्भिन्नं नास्ति। तत्र शिलारूपम् एव स्वरूपं तस्य भवति। शिलापुत्रकस्य शरीरम् इति कथं तत्र व्यवहारः सञ्जायते, तो किन्तु तत्रापि तथा व्यवहारः भवति इति कृत्वा तत्र यथा तत्र व्यवहारः भवति असहायेपि तत्र तादृशः मुख्यः व्यवहारः वर्तते, तथैव अत्रापि भवति। एवं सिप् प्रत्यय विषयेपि सिप् प्रत्ययः तत्र द्विविधः, इट् सहितोऽपि वर्तते, इट् रहितोऽपि वर्तते। इट् सहिता यथा जोषिषत् इत्यत्र, अत्र इट् सहितः वर्तते जुषि प्रीति सेवनयोः धातोः। यदा लेट् लकारः तिप् प्रत्ययः सिप् प्रत्ययः लेटो अडागमः
सिच् प्रसिप् प्रत्ययस्य इडागमः भवति तेन जोषिषत् इति रूपं सिद्ध्यति। अत्र तत्र इडागम विशिष्टः वर्तते, तद् अवयवभूतेन तत्र सकारः जायते। एवमेव तत् इड् रहितोऽपि वर्तते, यथा अत्र वक्षति इत्यात्रपि दत्तं। तो यथा तत्र प्रत्यय अर्थात् अत्रापि तत्र अर्थवत्वेन तादृशः व्यवहारः। तो अत्र लोके एवं भूतः व्यवहारः यथा भवति तथैव शास्त्रे भवति। अत्र एका शंका भवति यत् गौणमुख्योर्मुख्ये कार्यसम्प्रत्ययः, तर्हि यत्र इडागम विशिष्टः सिद्ध वर्तते तत्र षत्वं स्यात्, यत्र इडागम रहितः वर्तते तत्र न स्यात्। एवमेव स्य इत्यत्र स्यात्, केवलं सकार मात्रे प्रत्यय विवक्ष्यते न स्यात्। तो एवं एतेषु स्थलेषु गौणमुख्ये इति न्यायस्य प्रवर्तनात् तत्र एतत् समाधानं यद् भवतः वर्तते लोकविज्ञानात् इत्यस्य तत् समीचीनं न भवेत्। अत्र उच्यते गौणमुख्य न्यायः अत्र न स्वीक्रियते। न स्वीक्रियते तस्य किं तात्पर्यम्? अर्थात् यस्य आश्रयणेन लक्ष्यस्य सिद्धिर्भवति तस्यैव आश्रयणं क्रियते। यस्य आश्रयणेन लक्ष्य सिद्धिर्न भवति तन्नाश्रियते इति तात्पर्यम्। अतएव अत्र कैयटः व्याख्याति गौणमुख्य न्यायो अत्र नावतरति एवं रूपेण तादृशः व्यवहारः अत्र जायते। अत्र भाष्यकारस्य समाधान विषये द्विधा स्थितिः भवति। एकं समाधानं तत्र सिद्धांत सिद्धं भवति, एकं च समाधानं तत्र एकदेशी रूपं भवति। तदेव एकदेशी भाष्यं कथ्यते। एकदेशी भाष्यत्वं नाम यस्य भाष्यस्य स्वकीयेन वाक्येन बाधा जायते, तो यस्य अपरेण भाष्यग्रंथेन यस्य भाष्यग्रंथस्य बाधा भवति सः भाष्यग्रंथः एकदेशी भवति। अतएव एकदेशी दृष्ट्या यत् समाधानम् अत्र क्रियते तस्य पूर्वं व्यवहारः, अनन्तरं तत्र समाधानभाष्यं भविष्यति। तद्यथा लोके शाला समुदायो ग्रामः इत्युच्यते भवति च एकस्मिन्नपि एकशाला ग्रामः इति व्यवहारः। ग्रामः नाम तत्र लोके प्रसिद्धः यत्र अनेकानि भवनानि भवन्ति, तत्रापि तत्र अट्टालिकारहितानि अथवा तत्र न्यूनानि एव सन्ति, यत्र भवनानि एवं भूतानि अपि अट्टालिकायुक्तान्यपि भवन्ति, तत्र शाला समुदायः ग्रामः इति ग्रामस्य परिभाषा भवति। कदाचित् दृश्यते क्वचित् एवं भूतोपि ग्रामः भवति यत्र केवलम् एकम् एव भवनं तिष्ठति, तत्र समुदायत्वं नास्ति। तो शाला समुदायत्वाभावात् तत्र ग्राम इति व्यवहारः कथं स्यात्? किन्तु लोके तथापि दृश्यते। तो एक शालोपि ग्रामः भवति। अत्र उच्यते विषमः उपन्यासः, अर्थात् भवतः यः दृष्टान्तः भवता दत्तः वर्तते तत् शोभनं नास्ति। कथं? तत् ग्राम शब्दस्य बहुषु अर्थेषु व्यवहारः जायते। अस्तेव शाला समुदायो वर्तते, तद् यथा ग्रामो दग्धः, शाला समुदायेपि तत्र ग्राम शब्दः वर्तते। अस्ति बाट परिक्षेपेपि तद् यथा ग्राम प्रविष्टः। बाट परिक्षेपः नाम तत्र यस्य ग्रामस्य सीम्नि तत्र मुख्यः मार्गः प्रविष्टः भवति, तस्मिन् मार्गे आगमने सति ग्रामं प्रविष्टः इति व्यवहारः जायते। तो वाट परिक्षेपे भी भवति तस्य ग्राम शब्दस्य व्यवहारः। अस्ति मनुष्येषु वर्तते, मनुष्य विषयेपि तस्य व्यवहारः भवति। यथा ग्रामः गतः ग्रामः आगतः। यदा निमन्त्रणादि कार्यं क्रियते बहुषु ग्रामेषु तदा तत्रत्याः केचन जनाः गच्छन्ति। यदा तत्र द्वौ अपि जनौ आगतवन्तौ अथवा एकः अपि जनः आगतः तो सः ग्रामः आगतः, सः ग्रामः गतः इति व्यवहारः दृश्यते। तदा व्यक्तिविशेषेपि ग्राम शब्दस्य व्यवहारः भवति। एवं
अस्ति सारण्यके समीपके सस्थण्डलिके वर्तते ग्रामो लब्धः। यस्य ग्रामस्य यः सीम प्रदेशः वर्तते तत्र यद्यपि तत्र अरण्यक्षेत्रं वर्तते तदापि ग्रामं प्रविष्ट ग्रामः लब्धः इति व्यवहारः भवति। सीम्नि प्रदेशेऽपि आगते सति ग्रामः लब्धः इति व्यवहारो भवति। तस्य ग्रामस्य यः भूमिप्रदेशः तत्र प्रवेशेऽपि ग्रामः लब्धः इति व्यवहारः वर्तते। तो यदा तत्र शाला समुदाये बाटपरिक्षेपे मनुष्यविषये सारण्यके समीपस्थण्डलिके विषये ग्रामशब्दस्य व्यवहारः भवति तदा एकशालाः यः ग्रामः वर्तते तत्रापि अरण्यस्वरूपं वर्तते, सीमप्रदेशं वर्तते, प्रदेशः वर्तते, स्थण्डिलप्रदेशः वर्तते। तत्सर्वम् आदाय एकशालोपि यः ग्रामः तस्य समुदायः वर्तते तादृशं सर्वं समुदायम् अभिसमीक्ष्य एव अत्र एवं भूतः व्यवहारः भवति एकशालः ग्रामः। तो एकशालात्वेपि अन्येषु तत्र मनुष्य अरण्य सीम प्रदेश स्थण्डिल प्रदेशस्य सत्वात् एकशाला ग्राम इति व्यवहारः भवति तत्र असहायत्वं न वर्तते। अतः एतद् यद् उदाहरणं वर्तते तत् उचितं नास्ति। एवं रूपेण एतस्य खण्डनं कृतं। पुनः अपि एकदेशी समाधानम् अत्र अवतारयति भाष्यकारः। यथा तर्हि वर्णसमुदायः पदं, पदसमुदायः ऋक्, ऋक्समुदायः सूक्तम् इत्युच्यते। भवति च एतत् एकस्मिन्नपि एक वर्णं पदम्, एक पदारिक्, एकर्चं सूक्तम्। तत्र पदवर्णसमुदायः पदम् इति भवति। तत्र एकस्मिन् पदे तत्र अनेके वर्णाः भवन्ति, न्यूनातिन्यूनं वर्णद्वयं जायते। एवं तत्र अनेकानां पदानां यः समुदायः सः ऋक् कथ्यते, मन्त्रः कथ्यते। यस्मिन् तत्र अनेकाः ऋचः भवन्ति तादृश ऋक् समुदायः सूक्तं कथ्यते। किन्तु इत्थमपि दृश्यते एकवर्णं पदं, तत्र एकस्मिन् पदे एकः वर्णः एव भवति, कदाचित् इत्थमपि दृश्यते। एवमपि तत्र ऋग् भवति यत्र एकमेव पदं वर्तते। एवमपि सूक्तं भवति यत्र एका एव ऋग् भवति। तो अत्र एवं भूतः यः प्रयोगः वर्तते, तो यथा अत्र एक वर्णेपि पद व्यवहारः, एक पदेपि ऋग् व्यवहारः, एकर्चेपि तत्र सूक्त व्यवहारः, तो अत्रापि अर्थेन युक्तः व्यपदेशः अत्र भवितुमर्हति। पदं नाम अर्थः, ऋक् नाम अर्थः, सूक्तं नाम अर्थः। तो अत्र पदादीनाम अर्थात पदानां ऋङ्नां तत्र पदानां ऋचां सूक्तानां यः अर्थः, तो तादृश पद पदार्थयोः स्वरूपम् आदाय अत्र एक वर्णं पदम्, एक पदारिक्, एकर्चं सूक्तम् इति व्यवहारः सम्पद्यते इति एतस्य समाधानं भगवता भाष्यकारेण दत्तमत्र। सिद्धान्ती अत्र सम्यक्तया व्याख्याति। सः कथयति यथा तर्हि बहुषु पुत्रेषु एतदुत्पन्नं भवति, अयं मे ज्येष्ठः, अयं मे मध्यमः, अयं मे कनीयान्, भवति च एकस्मिन्नपि अयमेव मे ज्येष्ठः, अयमेव मे मध्यमः, अयमेव मे कनीयान्। तो पूर्वाणि यानि उदाहरणानि आसन्, यानि तत्र एकदेशितया भाष्यकारेण प्रदर्शितानि, तेषां समाधानं भाष्यकारेण स्वतः कृतम्, अतः तेषाम् उदाहरणत्वं सम्यक् न सिद्ध्यति। अतएव पुत्र विषये एतद् उदाहरणम् अत्र भगवता भाष्यकारेण उपस्थापितम्, यत् यस्य बहवः पुत्राः भवन्ति तेषु कश्चन ज्येष्ठः भवति, कश्चन मध्यमः भवति, कश्चन तत्र द्वितीयः मध्यमः भवति, अन्यः तत्र कनिष्ठः भवति। किन्तु कस्यचित् एकः एव पुरुषः,
स एव ज्येष्ठः कथ्यते, स एव मध्यमः कथ्यते, स एव कनीयान् कथ्यते। तो एवं रूपेण यथा एकस्मिन् पुत्रे एव ज्येष्ठत्वादि व्यवहारः भवति, तथैव अत्रापि एवं भूतः कश्चन यः प्रत्ययः वर्तते, यथा तत्र आदेश प्रत्यययोः इति विषये आगतम्। एवमेव तत्र एकाच्योदे प्रथमस्य इत्यत्र प्रथमस्य विषये वर्तते, प्रथमत्व व्यवहारः एकस्मिन् असहायेपि भवितुमर्हति। एवं लोकव्यवहारेण यथा एकस्मिन् ज्येष्ठत्वादि व्यवहारः, तथैव अत्रापि तत्र असहाये तत्र प्रथमत्व व्यवहारः, प्रथम एकाच्योदे प्रथमत्व इसी विषये। एवं तत्र प्रत्यावयवत्व व्यवहारः, आदेशावयवत्व व्यवहारः, एतदपि भवितुम् अत्र अर्हति। तदर्थं व्यवदेशवदेकस्य सूत्रस्य आवश्यकता नास्ति, परिभाषाया आवश्यकता नास्ति इति अनेन प्रतिपादितम्। द्वितीयमपि उदाहरणं भाष्यकारः अत्र वदति, तथा असूतायाम् अशोष्यमाणायां च भवति प्रथमगर्भेण हता इति। यथा कस्याश्चित् अनेके पुत्राः सन्ति, किन्तु प्रथमः यः गर्भः आसीत् सः तत्र असूतायाम् अशोष्यमाणायां च, अर्थात बहुकृतोपि प्रसूता प्रथम पुत्रेण काचित् हन्यते, तथा यापि प्रशोष्यते सापि काचित् पूर्वोत्पन्नेन पुत्रेण हन्यते इत्युभयोः उपादानम् अत्र होति। नापि प्रसूता नापि प्रशोष्यते, कुक्षिस्थेनैव गर्भेण हता, अतः तत्रापि प्रथम गर्भेण हता इति एवं रूपेण तत्र विचारः भवति। अत्र यः गर्भशब्दः वर्तते प्रथम गर्भेण, तत्र गर्भशब्दः अपत्यपर्यायः गर्भशब्दः वर्तते। तो तस्या एव योगताध्यवसायेन भाविगर्भापेक्षया प्रथमगर्भेण हतः इति व्यपदिश्यते। एवं बहुपुत्रेत्वेपि आद्यगर्भस्य प्रथमव्यपदेशदर्शनात् तथाविधस्य प्रथमगर्भस्य व्यवहारः दृश्यते। एवमेव तत्र अन्यत् अपि दृष्टान्तः वर्तते, तथा अनेत्यानाजग्मिषुः आह इदं मे प्रथमम् आगमनम्। यह तत्र यस्य बहुवारं तत्र आगमनं जातं कस्मिंश्चित् स्थलविशेषे, पूर्वम् आगमनं यदा स्मरति तत्र प्रथम व्यपदेशं करोति। स्मरण विषये यद्यपि गच्छति नहीं एकत्र एव तिष्ठति, परन्तु अनाजिंशु तत्र गन्तुमपि न रहति, किन्तु भाविगमनस्य बुद्ध्या आदाय तत्र इदं मे प्रथमम् आगमनं तत्र जातम् एवं रूपेण स्मरति। तो एवमेव अत्रापि तथा व्यपदेशः कर्तुं शक्यते एवं रूपेण व्यवहारस्य सत्वात् इत्थम् अत्र विचारः प्रवर्तते। पुनः तत्र एका आशंका अत्र भवति, यदा सर्वं लोकव्यवहारेणैव सिद्ध्यति तर्हि एतस्य सूत्रस्य का आवश्यकता? तात्पर्यं किम्? यस्य शास्त्रीय विषयस्यापि समाधानं लोकव्यवहारेण सिद्ध्यति तदर्थं शास्त्रीय वचनम् आवश्यकं नास्ति इति कृत्वा शास्त्रीय वचनं तत् तस्मिन् व्यवहारे आवश्यकं न भवति इति भाष्यकारस्य तात्पर्यम्। अतएव भाष्यकारः अत्र प्रश्नत्वेन उपस्थापयति आद्यन्तभावश्च शक्यः अवक्तुम्, अर्थात् ये सूत्रम् आवश्यकं नास्ति, एतत् सूत्रं न स्वीकरणीयम्। प्रश्नः भवति कथं? तदा उच्यते अपूर्वानुत्तरलक्षणत्वाद्यान्तद्वयोः सिद्धम् एकस्मिन्।
तत्र अपूर्वलक्षणः आदिः, अनुत्तरलक्षणः अन्तः। अपूर्वलक्षणः आदित्यस्य यस्मात् पूर्वं नास्ति, अविद्यमानं पूर्वं यस्मिन् असौ या यस्मात्, अविद्यमानं पूर्वं यस्मात् इति अपूर्वलक्षणः। अपूर्वः लक्ष्यते या अपूर्वेण लक्ष्यते इति अपूर्वलक्षणः आदिः। एवं तत्र अविद्यमानम् उत्तरं यस्मात् इति अनुत्तरः, तो अनुत्तरं लक्षणं यस्य असौ अनुत्तरलक्षणः अन्तः। तो एवं आद्यन्तयोः तत्र लक्षणं वर्तते। तो एतच्च एकस्मिन्नपि भवति, अर्थात आदित्व व्यवहारः एकस्मिन्नपि भवति, अन्तत्व व्यवहारः एकस्मिन् न भवति, समुदायेपि भवति। तो अपूर्वानुत्तरलक्षणत्वात् एतस्मात् कारणात् एकस्मिन् आद्यन्तापदिष्टानि कार्याणि भविष्यन्ति नार्थः आद्यन्तवद्भावेन। भाष्यकारः समादधाति। अनया रीत्या सूत्रस्य प्रत्याख्यानं कथयति, किन्तु स्वमतेन न कथयति, परमतेन कथयति। अर्थात् यदा अपूर्वानुत्तरलक्षणत्वात् एतस्मात् कारणात् एकस्मिन् आद्यन्तापदिष्टानि कार्याणि भविष्यन्ति, अर्थात आदिद्देशकं यत् कार्यम् अन्तोद्देशकार्यं तत् एकस्मिन् अपि असहाय भवितुम् अर्हन्ति। फलतः एतस्य आद्यन्तवदेकस्मिन् इति सूत्रस्य आवश्यकता नास्ति। एवं रूपेण प्रत्याख्यानम् एतस्य सूत्रस्य भाष्यदृष्ट्या पूर्वं प्रतीयते। अतः भाष्यकारः तत्र स्वनाम्ना स्वसिद्धान्तस्य स्थापनं विदधाति। गो नर्दीयस्त्वाह सत्यमेतत् सति तु अन्यस्मिन् इति। अर्थात आदि इत्यस्य व्यवहारः कुत्र भवति? सति अन्यस्मिन् यस्मात् पूर्वं नास्ति परम् अस्ति स आदि। सत्यन्यस्मिन् यस्मात् परं नास्ति पूर्वम् अस्ति स अन्तः। तो यावत् अयं तत्र स्वरूप विशेषः न गच्छति तावत् आदि व्यवहारः अन्त व्यवहारः लोके न दृश्यते। फलतः आदिद्देशकं यत् कार्यम् अन्तोद्देशकार्यं तत् असहाय न भवितुमर्हति। तदर्थम् एतत् सूत्रम् आवश्यकं वर्तते इति व्याख्यानं भगवता भाष्यकारेण अत्र प्रदत्तम्। अतएव कथयति को निष्ठा सत्यमेतत्, भवता कथनं सत्यं वर्तते तथा भवितुमर्हति, किन्तु सतित्वन्यस्मिन् यत् आद्यन्तयोः लक्षणं वर्तते तत्र सति तु अन्यस्मिन् यत्र पूर्वं नास्ति एवं रूपेण लक्षणे प्रतिपादितं वर्तते। फलतः एतस्य प्रवृत्तिर्न स्यात्। अपि च तत्र तादृशव्यवहारः आद्यन्तव्यवहारः तत्र न भवितुमर्हति। लोकेऽपि तथा तादृशव्यवहारः न वर्तते। अपि च यदा कदाचित् तथा स्वीक्रियते अपि तदा गौणमुखे परिभाषा अत्र सञ्चारः भवत्येव। शास्त्रे एव एतस्याः परिभाषायाः सञ्चालनं क्रियते। लोकेऽपि तथा दृश्यते। यथा तत्र लोकेऽपि तादृशः तद्यदा कश्चन तत्र निकटः सम्बन्धी भवति तत्र पुत्रव्यवहारः क्रियते। यदा तत्र अवरः भवति वयसा तदा पुत्र, किन्तु सः पुत्रः न भवति। अत एव पुत्रव्यवहारः तादृशः क्रियते। किन्तु यदा सम्पत्तेः विभाजनं भवति तो सम्पत्तेः भागः तस्मै न दीयते। यः औरसः पुत्रः तस्मै एव दीयते, अथवा दत्तक पुत्रः भवति तस्मै दीयते। तो दत्तक पुत्रः अपि पुत्रः एव भवति, यतोहि शास्त्ररीत्या तत्र पुत्रत्वस्य सम्पादनं क्रियते। शास्त्रेऽपि तादृशः व्यवहारः। अतएव अस्माकं तत्र सिद्धान्ते शास्त्रव्यतिरिक्तं किमपि ग्राह्यं न भवति। गीतामते उक्तं वर्तते तस्मात् शास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ। एवं रूपेण सम्यक् प्रतिपादनं तत्र कृतं वर्तते। अतः गौणमुख्यस्य न्यायस्य अत्र सत्वात्
तत्र आरोपिते आदौ अन्ते च शास्त्र प्रवृत्ति न स्यात्। अतएव अत्र वचनं क्रियते। वचनेन यदा तत्र आदौ आदित्य व्यवहारः अन्ते अन्तत्व व्यवहारः यदा केवल असहाय एकस्मिन् तत्र आदि व्यवहारः अन्त व्यवहारः यद् भवति तत्र शास्त्रेण भवति। तो शास्त्रेण तथा भवितुम् अर्हति। तत्र लोकदृष्ट्यापि तस्य व्यवहारस्य अभावात् तो शास्त्रं विना तत्र एकस्मिन् आदुद्देशकं कार्यम् अन्तोद्देशकार्यं न भवितुमर्हति इति कृत्वा एतत् शास्त्रम् आवश्यकमेव। गोनर्दीयस्त्वा सत्यमेतत् सत्यन्यस्मिन् इति वाक्येन भाष्यकारः सम्यक्तया प्रतिपादयति। अतएव भाष्यकारः एतस्य सूत्रस्य प्रयोजनानि अग्रे आकांक्षते। कानि पुनः अस्य योगस्य प्रयोजनानि चेत् भगवता भाष्यकारेण एतत् सूत्रं प्रत्याख्यातं स्यात्। कानि पुनः अस्य योगस्य प्रयोजनानि इति तावत् जिज्ञासा एव न भवेत्। जिज्ञासा अत्र कृता वर्तते। अनेन ज्ञायते एतत् सूत्रं प्रत्याख्यातं नास्ति, अपि तु एतत् सूत्रमपि आवश्यकं वर्तते। अपि च व्यपदेशपदे कस्मिन् इति परिभाषापि आवश्यकी वर्तते। सापि स्वीकरणीया अनैव रीत्या। यतोहि आद्यन्तपदे कस्मिन् इति सूत्रे तो आदिद्देशकं कार्यम् अन्तोद्देशकं कार्यम् अनेन सूत्रेण स्यात्, किन्तु अन्यानि यानि कार्याणि पूर्वं प्रदर्शितानि सन्ति तेषां समाधानं तत्र विधातुम् एषा परिभाषा अपि तत्र उचिता वर्तते। अत्र प्रयोजन विषये भाष्यकारः वार्तिककारः तत्र कथयति। आदिवत्वे प्रयोजनं प्रत्यय इनित्याद्युदात्तत्वे। तो प्रत्ययस्य आदिः उदात्तः भवति। अत्र तत्र प्रत्ययः आदिउदात्तः इति लिखितं वर्तते। यदा तत्र बहुवच प्रत्ययः भवति तदा तु तत्र यः तस्य आदिः स उदात्तः स्यात्। यदा एकाच प्रत्ययः वर्तते तस्य आदित्वाभावात् आदि व्यवहाराभावात् तस्य आदिः उदात्तः कथं स्यात् इति प्रश्नः। यथा अत्र भाष्यकारः उदाहरणं प्रयच्छति। कर्तव्यं तैत्तिरीयं क्रियधातोः तव्यत् प्रत्यये कृते अथवा तव्य प्रत्यये कृते अत्र कर्तव्यम् इति रूपं सिद्ध्यति। एवं अत्र तित्तिर शब्दात् अत्र क्षण प्रत्यये कृते सति तैत्तिरीयः इति शब्दः सिद्ध्यति। अत्रापि ई आदेशे सति अयमपि ई इति रूपेण यः प्रत्ययः वर्तते सः तस्य आदिः ईकारः उदात्तः भविष्यति। किन्तु उपगोरपत्यं कपटोः कुपटोः अपत्यं या कापटोः अपत्यं कपटोः अपत्यम् इति विग्रहे यः अप्रत्ययः भवति अण्प्रत्ययः अमात्ररूपं तस्य स्वरूपं वर्तते तत्र आदित्व व्यवहारः न स्यात्। यतोहि सः एकाकी वर्तते असहायः वर्तते सः उदात्तः कथं स्यात्। एवं नित्यादिर्नित्यमिति सूत्रेण यः यकारित संज्ञकः प्रत्ययः नकारित संज्ञकः प्रत्ययः तस्य आदिः उदात्तः भवति। यथा अहिचुम्बकायिनी आग्निवेश्य तो अहिचुम्बकायिनी यत् तत्र फक् प्रत्ययः तेन अत्र आयन आदेशे आकारः आदि भवति स उदात्तः स्यात्। तो अत्र अतएव अत्र तत्र नित्यादि नित्यमिति सूत्र तत्र फै प्रत्ययः भविष्यति। तो यकारस्य इत्संज्ञकत्वात् तत्र आदि उदात्तः स्यात्। किन्तु अग्निवेश्यः इत्यत्र
एवं तो अत्र अग्निविषयात् तत्र यय प्रत्ययः भवति। तत्रापि यकार इति संज्ञकः, तत्रापि अत्र भवितुमर्हेत्, किन्तु गार्ग्यः कृतिः। तो गार्ग्यः कृतिः इत्यत्र कथं स्यात्? यतो हि गार्ग्यः इत्यत्र अग्निवेश्यः, अहिचुम्बकायिनिः अग्निवेश्यः। अहिचुम्बकायिनिः इत्यत्र फीय प्रत्ययः वर्तते, फय प्रत्ययः, यतो हि अत्र इकारः वर्तते। तो फकारस्य आयन आदेशे आयनी इति रूप से स्यात्। अत्र इत्यादि नित्यं सूत्रेण आकारः उदात्तः भवति। नित्यादि नीति सूत्रेण अग्निवेश्यः इत्यत्रापि तथैव भवितुमर्हति, किन्तु गार्ग्यः कृतिः इत्यत्र गार्ग्यत्र यय प्रत्ययः यकार मात्रः अत्र वर्तते। एवं कृतिः अत्र तीन मात्रः तत् ति मात्रम् इति प्रत्ययः वर्तते। नित्यादि नित्यम् इति सूत्रेण अपि अत्रापि उदात्तता भवति। तो अत्र उभयत्र केवलं प्रत्ययस्य तत्र केवलम् एकास्त्वात् अत्र प्रत्ययादित्व व्यवहारः कथं स्यात् इति प्रश्नः भवति। अतः एतेषां समाधानं कदा स्यात्? यदा एतत् आद्यन्तपदेकस्मिन् इति सूत्रं भवति, तेन एकस्मिन् अपि अत्र आद्यव्यवहारः अन्त्यत्वव्यवहारः जायते, तेन अत्रापि नित्यादि नित्यमिति सूत्रेण गार्ग्यः कृतिः इत्यत्रापि उदात्तता सिद्ध्यति, औपगवः कापटवः इत्यत्रापि उदात्तता सिद्ध्यति। द्वितीयं प्रयोजनमत्र दत्तं वर्तते बलादेरार्धातुकः सेट् प्रयोजनम्, अर्थात् बलादेरार्धातुकः सेडागमः स्यात्। तो अत्र करिष्यति हरिष्यति इत्यत्र स्यात्, यतो हि श्यो इति वर्तते। तो अत्र बल भवति तत्र षकारः, तो बलादि आर्धातुकः भवति श इति। किन्तु जोषिषत् इत्यत्र कथं स्यात्? जोषित जुषि प्रीति सेवनया धातोः लेट् लकारस्य रूपम्। अत्र यः यस्य इडागमः भवति स सकार मात्रः प्रत्ययः वर्तते, तत्र तस्य अर्धातुक संज्ञा जायते, किन्तु सः बलादिः नास्ति, बलरूपः एव वर्तते। तर्हि कथं तत्र अत्रापि इडागमस्य प्राप्तिः स्यात् इति जोष्यत् इति विषये चिन्तनं वर्तते। एवमेव यस्मिन् विधिस्तदादित्वे प्रयोजनं, यस्मिन् विधिस्तदावल ग्रहणे तस्मिन् क्रियमाणे अचिष्णु धातुर्व्यवहारयोगौ इति सूत्रेण अत्र इयं भवति अलग्रहणे विषये। अत्र श्रियः भुवः, तो श्री धातोः भ्रू धातोः जस् प्रत्यये इयं सति श्रियः भ्रुवः इति रूपः भवति। तो अत्र अजादिः भवति प्रत्ययः, यतो हि जस् इति प्रत्ययः त अस् इति रूपं सर्वभवत् तत् अजादित्वं तत्र स्यात्। किन्तु श्रियौ भ्रुवौ यदा औ प्रत्ययः या अचमात्रः वर्तते सः प्रत्ययः, तर्हि तत्र आदित्य व्यवहारः कथं स्यात्? अतः अत्र श्रियौ भ्रुवौ इत्यत्र इयं न स्यात्। एतदर्थम् एतत् तत्र सूत्रं वर्तते आद्यन्तपदेकस्मिन् इति सूत्रं तत्र आवश्यकं वर्तते। एवमेव अजाद्याट्त्वे प्रयोजनम्, आड्जादीनां तत्र आट् इत्यस्य आगमः भवति। तत्र ऐक्षिष्ट ऐहिष्ट अत्र तु स्यात्, ईक्ष धातुः वर्तते, इह धातुः वर्तते। तत्र लुङ् लकारे सति अत्र आडागमः स्यात्, यतो हि अत्र तो अजादिः धातुः वर्तते इह इति ईक्ष इति। किन्तु यदा इङ् अध्ययने इति धातुः वर्तते, अत्र कथं स्यात्? तत्र केवलम् इ मात्रं धातुस्वरूपं वर्तते, तत्र न भवितुमर्हति। तो एवं आदि विषये एतानि प्रयोजनानि दर्शितानि सन्ति यत्र आदिम उद्देश्य कार्याणि विधीयन्ते। अतएव आदिवत्वे प्रयोजनं प्रत्यय नित्यादि दातत्वे इति तत्र कथितम्। एवमेव अन्त विषये प्रयोजनानि सन्ति, तेषां विवेचनं वयं श्वः कर्ता स्मः। अद्य अत्रैव विरम्यते। जयतु संस्कृतं, जयतु भारतं। सर्वेभ्यो नमः।